नामधेयस्य तस्य धर्मकान्तायाः ललितानामधेयवत्याः साईकिरणनामधेयस्य विजयदुर्गानामधेयस्य नागश्रीविद्यानामधेयस्य साईचरणनामधेयस्य साईवेङ्कटसारिकानामधेयस्य सह कुटुम्बानां क्षेमदासितर्थं भार्गवसगोत्रोद्भवस्य रवीन्द्रनामधेयस्य शैलजानामधेयस्य श्रीनिधिनामधेयस्य श्रीजानामधेयस्य पशुपलेलगोत्रोद्भवस्य राजरेड्डिनामधेयस्य सरितानामधेयस्य दिव्यानामधेयस्य धीरजनामधेयस्य सह कुटुम्बानां क्षेमदासितर्थं कुटुम्बागोत्रोद्भवस्य रामलिंगारेड्डिनामधेयस्य शारदारेड्डिनामधेयस्य ऋतिकारेड्डिनामधेयस्य दीक्षिकारेड्डिनामधेयस्य सह कुटुम्बानां क्षेमदासितर्थं वीरभागगोत्रोद्भवस्य तिरुपतिरेड्डिनामधेयस्य मञ्जुलानामधेयवत्याः श्रीनिधिरेड्डिनामधेयस्य श्रीशान्तरेड्डिनामधेयस्य सह कुटुम्बानां क्षेमदासितर्थं कुटुम्बगोत्रोद्भवस्य इन्द्रारेड्डिनामधेयस्य प्रशान्तिनामधेयवत्याः सायनरसिंहारेड्डिनामधेयस्य कमलकान्तरेड्डिनामधेयस्य कामळगोत्रोद्भवस्य राघवेन्द्ररेड्डिनामधेयस्य मंजुभार्गवीनामधेयस्य अंजनारेड्डिनामधेयस्य संजयरेड्डिनामधेयस्य सह कुटुम्बानां क्षेमदासितर्थं रेचन्दगोत्रोद्भवस्य सुरेन्द्ररेड्डिनामधेयस्य देविकानामधेयस्य श्रीकररेड्डिनामधेयस्य मनसुखरेड्डिनामधेयस्य सह कुटुम्बानां क्षेमदासितर्थं भारद्वाजगोत्रोद्भवस्य चन्द्रमौळिनामधेयस्य श्रीवाणीनामधेयस्य मल्लिकानामधेयस्य साई विश्वनाथनामधेयस्य दावल्यनामधेयस्य निधीरनामधेयस्य साई चरणीनामधेयस्य मोहननामधेयस्य सह कुटुम्बानां क्षेमदासितर्थं भरद्वाजगोत्रोद्भवस्य रेणुकाबाईनामधेयस्य आनन्दसिंहनामधेयस्य निहारिकापरमितनामधेयस्य वैभवनामधेयस्य सुरेन्द्र अनोदसिंहनामधेयस्य सह कुटुम्बानां क्षेमदासितर्थं सुभीक्षुतगोत्रोद्भवस्य रामचन्द्रनामधेयस्य गीतानामधेयस्य प्रवीण नामधेयस्य सुनीता नामधेयस्य कार्तिकेय नामधेयस्य कल्याण राम नामधेयस्य सह कुटुम्बानां क्षेमदासितर्थं श्रीशैलगोत्रोद्भवस्य रमेश नामधेयस्य श्रीवाणी नामधेयस्य अपर्णा नामधेयस्य भव्य नामधेयस्य विशालाक्षी नामधेयस्य सह कुटुम्बानां क्षेमदासितर्थं पैडिपालगोत्रोद्भवस्य वेणुगोपालरेड्डिनामधेयस्य रमादेवीनामधेयवत्याः मनीषरेड्डिनामधेयस्य मेधश्रीनामधेयवत्याः सह कुटुम्बानां क्षेमदासितर्थं वेन्नकुलगोत्रोद्भवस्य अमरेन्द्रनामधेयस्य पद्मावतीनामधेयवत्याः प्रतिभानामधेयस्य सह कुटुम्बानां क्षेमदासितर्थं कौण्डिन्यगोत्रोद्भवस्य पाशं महेन्द्रगौडनामधेयस्य बिन्दुश्वासनामधेयस्य महतेजस्वीनामधेयस्य श्रीवल्लिकेशदत्तानामधेयस्य सह कुटुम्बानां क्षेमदासितर्थं वाग्धूलसगोत्रोद्भवस्य रविरामकृष्णशर्मनामधेयस्य रमादेवीनामधेयवत्याः साई कौशिकशर्मनामधेयस्य साई कीर्तनामधेयस्य हरितगोत्रोद्भवस्य विश्वनाथ जयशंकरनामधेयस्य गिरिजानामधेयस्य वेंकटविश्वेश्वरनामधेयस्य श्री अपर्णनामधेयस्य शिवशंकर विद्यारण्यनामधेयस्य भानुविनायकनामधेयस्य श्रीदेशानामधेयस्य वेदस्वीनामधेयवत्याः मौक्तिकानामधेयवत्याः सह कुटुम्बानां क्षेमदासितर्थं श्रीवत्ससुगोत्रोद्भवस्य राजशेखरनामधेयस्य कृष्णमालनामधेयवत्याः शशाङ्कनामधेयस्य षण्मुखकीर्तिनामधेयस्य मुक्कराणगोत्रोद्भवस्य लक्ष्मीनरसिंहारेड्डिनामधेयस्य पल्लवीनामधेयवत्याः सायमोगरेड्डिनामधेयस्य बद्धविशालरेड्डिनामधेयस्य रामरेड्डिनामधेयस्य सह कुटुम्बानां क्षेमदासितर्थं पप्पगोत्रोद्भवस्य सिंहतेजागौडनामधेयस्य लक्ष्मीप्रसन्ननामधेयस्य सह कुटुम्बानां क्षेमदासितर्थं आत्रेयऋषिगोत्रोद्भवस्य रविकिरणनामधेयस्य राजश्रीनामधेयस्य हितांश्रीनामधेयस्य यशवन्तनामधेयस्य सत्यमनामधेयवत्याः हरितसुगोत्रोद्भवस्य हरिकेशवरब्रह्मनामधेयस्य सत्य जयप्रदानामधेयवत्याः कौण्डिन्यसुगोत्रोद्भवस्य रामकृष्णनामधेयस्य अगस्त्यमहर्षिगोत्रोद्भवस्य सत्यनारायणनामधेयस्य सुवर्णनामधेयस्य यशवन्तनामधेयस्य चन्द्रमनामधेयवत्याः मञ्जुषिगोत्रोद्भवस्य सन्तोषनामधेयस्य श्रीवाणीनामधेयवत्याः रिवणार्यनामधेयस्य भारद्वाजगोत्रोद्भवस्य जगदीशचन्द्रनामधेयस्य राज्यलक्ष्मीनामधेयवत्याः रोहिणीनामधेयस्य अभिषेकनामधेयस्य मेघस्रवन्तीनामधेयस्य पब्बश्रीयानामधेयवत्याः आर्यनामधेयस्य धनिष्ठनामधेयस्य शैलेशनामधेयस्य अनुषानामधेयस्य भारद्वाजगोत्रोद्भवस्य प्रवीणकुमारनामधेयस्य शिरीषनामधेयस्याः दुर्गा प्रणव देशपाण्डेनामधेयस्य अनयो देशपाण्डेनामधेयस्य सह कुटुम्बानां क्षेमदासितर्थं परिपालगोत्रोद्भवस्य काव्यारेड्डिनामधेयस्य सतीशरेड्डिनामधेयस्य सह कुटुम्बानां क्षेमदासितर्थं बोडगोत्रोद्भवस्य गोवर्धननामधेयस्य चन्द्रनामधेयस्य सान्वीनामधेयस्य सौम्यसायनामधेयस्य संजयनामधेयस्य सह कुटुम्बानां क्षेमदासितर्थं कमण्डलगोत्रोद्भवस्य शिवप्रसादनामधेयस्य नागरत्ननामधेयस्य प्रह्लादनामधेयस्य कौशिकसुगोत्रोद्भवस्य सीतारामाञ्जनेयनामधेयस्य सह कुटुम्बानां क्षेमदासितर्थं कौण्डिन्यसुगोत्रोद्भवस्य सीतामहालक्ष्मीनामधेयस्य लक्ष्मीनरसिंहशास्त्रीनामधेयस्य कामेश्वरनामधेयवत्याः अच्युतरामकृष्णनामधेयस्य भगिनीपालगोत्रोद्भवस्य सुमन्तरेड्डिनामधेयस्य साहित्यारेड्डिनामधेयस्य श्रीदीपरेड्डिनामधेयस्य अभियारेड्डिनामधेयस्य उपनेणगोत्रोद्भवस्य पुरुषोत्तमनामधेयस्य सुकन्यानामधेयस्य फलपालगोत्रोद्भवस्य सुधाकररेड्डिनामधेयस्य अरविन्दनामधेयस्य अर्जुननामधेयस्य स्वाहानामधेयस्य निशान्तनामधेयस्य एडगोत्रोद्भवस्य दयाकरेड्डिनामधेयस्य हेमलतानामधेयवत्याः माधुकगोत्रोद्भवस्य अनिलरेड्डिनामधेयस्य अर्चनानामधेयस्य श्रीजगौरीनामधेयस्य राहुलनामधेयस्य कौशिकसुगोत्रोद्भवस्य निरञ्जनदेशायनामधेयस्य सुवनादेशायनामधेयस्य पाण्डवलगोत्रोद्भवस्य शिवनागमणिनामधेयस्य सन्दीपजयनामधेयस्य महेशनामधेयस्य सह कुटुम्बानां क्षेमदासितर्थं चिण्डेगोत्रोद्भवस्य बालमणिनामधेयस्य कौण्डिन्यसुगोत्रोद्भवस्य रविनामधेयवत्यस्य सुनीतानामधेयवत्याः भव्यतेजानामधेयस्य काश्यपसुगोत्रोद्भवस्य रमणमूर्तिनामधेयस्य अरुणश्रीनामधेयस्य माधवीनामधेयस्य प्रशान्तनामधेयस्य सह कुटुम्बानां क्षेमदासितर्थं कौण्डिन्यगोत्रोद्भवस्य वेङ्कटेशगौडनामधेयस्य सन्तोषीनामधेयवत्याः निहान्तगौडनामधेयस्य निशान्तगौडनामधेयस्य सदृशगोत्रोद्भवस्य वेङ्कटेशनामधेयस्य चन्द्रकलानामधेयवत्याः राजेशनामधेयस्य सुरेशनामधेयस्य राकेशनामधेयस्य सह कुटुम्बानां क्षेमदासितर्थं पेडुकुलगोत्रोद्भवस्य श्यामसुन्दरनामधेयस्य दिव्यानामधेयस्य साई सहस्रनामधेयस्य चवरमहर्षिगोत्रोद्भवस्य
रविकुमार नामधेयस्य श्रीश नामधेयस्य हैंदवी नामधेयस्य प्रमीळम नामधेयत्याः इंपल्लपुत्रो दुस्य लक्ष्मीदेवी नामधेयस्य वीरशेखर रेड्डी नामधेयस्य कत्ति श्रावणी रेड्डी नामधेयस्य बसुलेटी पुत्रो दुस्य राम नामधेयस्य सुमलता नामधेयस्य सात्विक नामधेयस्य यशस्विनी नामधेयस्य चंद्रशेखर नामधेयस्य सविता नामधेयत्याः वर्षित नामधेयस्य श्रीवर्ष नामधेयस्य श्रीमन कुमार नामधेयस्य कविता नामधेयस्य प्रणति नामधेयस्य जीविता नामधेयत्याः सहकुटुम्बानां क्षेमदा सिद्धतं कामकाय सुसमत सुगोत्रो दुस्य सत्यनारायणराव नामधेयस्य पद्मावती नामधेयत्याः कामकाय सुसमत सुगोत्रो दुस्य वेंकटरमणमूर्ति नामधेयस्य इंदिरादेवी नामधेयत्याः लक्ष्मीनारायण नामधेयस्य कामकाय सुसमत सुगोत्रो दुस्य गुरुनाथराव नामधेयस्य लीलावती नामधेयस्य राघवेंद्र नामधेयस्य शुभलक्ष्मी नामधेयत्याः महालक्ष्मी नामधेयस्य सत्यश्रुति नामधेयस्य कामकाय सुसमत सुगोत्रो दुस्य रविशंकर नामधेयस्य सत्यभावनी नामधेयस्य कामकाय सुसमत सुगोत्रो दुस्य कृष्णमोहन नामधेयस्य पद्मप्रिया नामधेयत्याः काश्यपसुगोत्रो दुस्य मधुसूदनराव नामधेयस्य गायत्री नामधेयस्य भानु ब्रह्मसुगोत्रो दुस्य रमेश नामधेयस्य ज्योति नामधेयस्य वेंकटेश झांसी नामधेयस्य अद्वैत नामधेयस्य साई कृष्ण नामधेयस्य गायत्री नामधेयत्याः भानुमन ब्रह्मसुगोत्रो दुस्य दासु संजय नामधेयस्य गोरुगटिगोत्रो दुस्य चंद्रकला नामधेयस्य शांता नामधेयत्याः सहकुटुम्बानां क्षेमदा सिद्धतं वीरवंकलगोत्रो दुस्य अरुणा नामधेयस्य अखिल रेड्डी नामधेयस्य निखिल रेड्डी नामधेयस्य भरद्वाज गोत्रो दुस्य सूर्यप्रकाश नामधेयस्य माधवी नामधेयस्य कार्तिकेय नकुल नामधेयस्य कार्तिकेय वकुल नामधेयस्य कौशिक गोत्रो दुस्य रामराव नामधेयस्य सरस्वती नामधेयत्याः पवनकृष्ण नामधेयस्य गीता नामधेयस्य महती नामधेयस्य प्रणति नामधेयस्य इंदुमती नामधेयत्याः सहकुटुम्बानां क्षेमदा सिद्धतं विष्णुबालगोत्रो दुस्य ज्योतिष्फलराव नामधेयस्य श्रीलक्ष्मी नामधेयस्य हेमंतेश्वरी नामधेयस्य सूर्यप्रकाशराव नामधेयस्य गंधशील गोत्रो दुस्य लिखित विजय नामधेयस्य भुयकार गोत्रो दुस्य जगन नामधेयस्य सुकन्या नामधेयस्य वैष्णवी नामधेयस्य विनय नामधेयस्य शांडिल्य गोत्रो दुस्य नव्य नामधेयत्याः आत्रेय गोत्रो दुस्य लीलावती नामधेयस्य श्रीमंत कुमार नामधेयस्य श्रीज नामधेयस्य चर्कुनाळ गोत्रो दुस्य सिंगिरेड्डी प्रसाद रेड्डी नामधेयस्य साहित्य रेड्डी नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्धतं रोहितसु गोत्रोद्भवस्य रामचंद्रराव नामधेयस्य निर्मला नामधेयत्याः पृथ्वी नामधेयस्य उज्ज्वला नामधेयस्य दीप्ति नामधेयस्य यत्नोळ गोत्रो दुस्य भुवनेश्वर रेड्डी नामधेयस्य रवळीकर नामधेयत्याः मनमित रेड्डी नामधेयस्य निहांश रेड्डी नामधेयस्य पडगशिल गोत्रो दुस्य श्रीनिवास नामधेयस्य गीता नामधेयस्य संतोष कुमार नामधेयस्य मैथिली नामधेयस्य अखिल कुमार नामधेयस्य श्रीमान पुलिगोळ गोत्रो दुस्य अंकमसोदर नामधेयस्य वेंकट सतीश नामधेयस्य अन्नपूर्णम्मा नामधेयत्याः श्री संदेश नामधेयस्य प्रज्ञा नामधेयस्य श्रीमान शिरकोटी गोत्रो दुस्य शिवाजी नामधेयस्य मंजुला नामधेयस्य अन्नपूर्णम्मा नामधेयत्याः हर्षद नामधेयस्य ईशा नामधेयत्याः पम्मेडिपल्ल गोत्रो दुस्य अन्नपूर्ण साम्राज्यं नामधेयस्य वशिष्ठ गोत्रो दुस्य वेंकट श्रीनिवास बालगायत्री नामधेयस्य अनघा नामधेयत्याः श्री लक्ष्मी नरसिंह वेंकट प्रणव साई शर्मा नामधेयस्य कौंडिन्य गोत्रोद्भवस्य लोहिता ललिता नामधेयस्य रोहितराज नामधेयस्य माधुरी नामधेयस्य शिवराज नामधेयस्य विधिकाराज नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं मम अस्माकं सहकुटुम्बानां क्षेमस्थैर्य धैर्य वीर्य विजय भयारोग्यैश्वर्याभिवृद्ध्यर्थं धर्मार्थकाम्य मोक्षचतुर्विधफलपुरुषार्थसिद्ध्यर्थं मुखे शुद्ध आचरणीयं समर्पयामि स्नपयामि आपोषिष्यामि औभवहस्तानपूर्चेत धातना माहेरणाय चक्षसे यो वैश्वतमो रसस्तस्य भाजयते हनः उषादीर्घमातरः तस्मारङ्गमामको यस्य क्षयाय जिन्वधः आतोषणेऽथ जनः महागणाधिपतये नमः शुद्धोदक स्नानं समर्पयामि शुद्धोदक स्नानान्ते इति पञ्चामृतस्नानम् आप्यायस्वेति क्षीरम् आप्यायस्व समेत तेजस्वतस्वंष्ण्यं भवाभाजस्य संगते महागणाधिपतये नमः क्षीरस्नानं समर्पयामि दधिक्रावण्णो इति दधिक्रावण्णो अकारशञ्चिष्टास्य वाजिनः सुरभिणो मुखाकरप्रणाय भूषिताधुतो दधिस्नानं समर्पयामि शुक्रमसि इति आज्यं शुक्रमसि ज्योतिरसिते जोषितेजो वसवितोत्मनः तच्छित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः मधुभाता इति मधुभाता रतायते मधुक्षरस्मृतः माध्वेर्न सन्तोषधीः मधुनक्तमदोषसि मधुमत्पार्थिवकं रजः मधुद्योरस्तु न पिता मधुमान्नो वनस्पतिर्मधुमामस्तु सूर्यः मधुस्नानान्ते स्वादुपवसदिव्याय जन्मने स्वादुन्द्राय स्वावेतेतु नाम्ने स्वाधर्मित्राय वरुणाय वायवे बृहस्पतये मधुमान्मदाभ्यः इति शर्करेण स्नपयामि शर्करस्नानं समर्पयामि ॐ पञ्चामृतस्नानान्ते पुनः शुद्धोदकेन स्नानम् आभोहिष्ठामि भवः स्नानमूर्जयते धातना महेरणाय चक्षसे यो वैश्वतमो रसः तस्य भाजयते हनः उषतीव मातरः तस्मादङ्गमाम्भो यस्य क्षयाय जिन्वधः आपोषणयथ जनः महागणाधिपतये नमः पंचामृतस्नानान्ते पुनः शुद्धोदकस्नानं समर्पयामि ॐ नमस्ते धूपमाघ्रापयामि नित्यमङ्गलानि भवन्तु
आर्यते हनः उष्यतिरुमातरः तस्मादङ्गमामुपसक्षयाय बिम्बधः आपोजनभाजनः परमेश्वराय नमः शुद्धोदकस्नानं समर्पयामि पंचामृतस्नानम् ये पंचामृत घटना आप्यायस्य समेतस्य विष्णुभराजसंगदे श्री परमेश्वराय नमः क्षीरस्नानं समर्पयामि सद्योजातं प्रकटयामि सद्योजाताय वै नमो नमः भवे भवेन अतिभवेश्वराय नमः दधिक्रावणो इति दधि ओम सद्योजातं प्रकटयामि सद्योजाताय वै नमो नमः भवे भवेन अतिभवेश्वराय नमः दधिस्नानं समर्पयामि शुक्रमासी इति आज्यम शुक्रमासी ज्योतिषिके दोषिके ज्योतिषसमर्पणा तच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः आज्यस्नानं समर्पयामि आज्यस्नानं समर्पयामि मधुबाता इति मधुबातारतायते मधुक्षरन्ति सुन्दरः माधेन सन्तोषदीः मधुनक्तमुदोषति मधुमत्पार्थिवगुरजः मधुद्योरस्मत्पिता मधुमान्नो वनस्पतिर्मधुमाम् अस्तु सूर्यः मा दुर्गावो भवन्तु नः इति मधुस्नानं समर्पयामि स्वादुपवस्विद्याय जन्मने स्वादरिन्द्राय स्वावेतु नाम्ने स्वादमित्राय वरुणाय वायवे बृहस्पतये मधुमाम् अदाद्यः इति शर्करस्नानं समर्पयामि शर्करस्नानं समर्पयामि या परिनीर्या अभल अपुष्पाय सुष्टिनेः बृहस्पति प्रसूतास्थानं मुञ्चन्त्वगुं हसः फलोदकं समर्पयामि फलोदकस्नानं समर्पयामि अथ रुद्रस्नानम् ओम नमो भगवते रुद्राय ओम संचमेम यश्चमे प्रियंचमे कामश्चमे कामश्चमे सोमनसश्चमे भद्रंचमे श्रेयश्चमे वशश्चमे यशश्चमे भृगश्चमे द्रोणंचमे यन्ताजमे दत्ताजमे क्षेमश्चमे धृतिश्चमे महश्चमे संविश्चमे ज्ञातंचमे सुश्चमे परशुश्चमे श्रीरंजने यस्चमे रतंचमे मृतंचमे यक्ष्मंचमे नामश्चमे जीवादश्चमे दीर्घायुतंचमे नमित्रंचमे भयंचमे सुकंचमे श्रीनंचमे शूषाचमे सुदिनंचमे ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यवाहुदोदकेशवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः याचक्षुस्वरं बभूवते नमः शिवाशिव्याय तृतीयान रुद्रमणय यादेर्दशिवातनोरा घोराभावकाशिनी तयानस्त विशुद्धवया गिरिशन्ताभिचारसीः या विशङ्गिरिशन्तहस्तेभिः शिवाङ्गिरकृताङ्क्रमाहि मुञ्जयः प्रहं जगदौ शिरेर्वचसा गिरिसा अच्छावधामसि यथा नसुरनुजरेषु विस्मनासदो